भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दं दिनमपि रजनी सायं प्रातः शिशिरवसन्तो पुनरायातः कालक्रीडति गच्छति यायो कालक्रीडति गच्छति यायो तदपि न मुञ्चति याशावायो भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले सम्प्राप्ते सन्निहिते काले नहि रक्षते डोक्रिङ्करणे भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दम् अग्रे वह्नि पृष्ठे भानु रात्रौ चिबुकसमर्पित जानु अग्रे वह्नि पृष्ठे भानु रात्रौ चिबुकसमर्पित जानु करतल भिक्षा तरुतलवास करतल भिक्षा तरुतलवास तदपि न मुञ्चते आशापाश भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् यावत् वेतोपार्जन सक्त तावत् निज परिवारो रक्तः यावत् वेतोपार्जन सक्त तावत् निज परिवारो रक्तः पश्चातावति जर जरते पश्चातावति जर जरते वार्तां पृच्छति कोऽपि न गेः भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दम् जटिलो मुण्डी लुञ्चितकेशः काषायां
जटिलो मुण्डे लुञ्चितकेशः काषायाम्बर बहुकृतवेषः पश्यन्नपि च न पश्यति मूढो पश्यन्नपि च न पश्यति मूढो युदरनिमित्तं बहुकृतवेष भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् भगवत गीता किंचिदधीता गंगा जललव कणिका पीता भगवत गीता किंचिदधीता गंगा जललव कणिका पीता सकृदपि यस्य मुरारि समर्चा सकृदपि यस्य मुरारि समर्चा तस्य यम किं कुरुते चर्चां भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दम् अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तूडम् अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चते आशापिण्डं भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दम् बालस्तावत् क्रीडासक्तः तरुणास्तावत् तरुणिरक्तः बालस्तावत् क्रीडासक्तः तरुणस्तावत् तरुणिरक्तः वृद्धस्तावत् चिन्तामग्नः वृद्धस्तावत् चिन्तामग्नः परमे ब्रह्मणि कोऽपि न लग्नः भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढ
पुनरपि जननं पुनरपि मरणं पुनरपि जननि जठारे शयनं पुनरपि जननं पुनरपि मरणं पुनरपि जननि जठारे शयनं इह संसारे खलु दुस्तारे इह संसारे खलु दुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दं पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः पुनरपि ययनं पुनरपि वर्षं पुनरपि ययनं पुनरपि वर्षं तदपि न मुञ्चते आशामर्षं भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दं वयसि गते कः कामविकारः शुष्के नीरे कः कासारः वयसि गते कः कामविकारः शुष्के नीरे कः कासारः नष्टे द्रव्ये कः परिवारो नष्टे द्रव्ये कः परिवारो ज्ञाते तत्त्वे कः संसार भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं नारीस्तनभरणाभिनिवेशं मिथ्या मायामोहावेशं नारीस्तनभरणाभिनिवेशं मिथ्या मायामोहावेशं एतन्मांसवसादिविकारम् एतन्मांसवसादिविकारं मनसि विचारय वारं वारं भज गोविन्दं भज गोविन्दं
भज मूढमते भज गोविन्दं भज गोविन्दम् कस्त्वं कोऽहं कुत आयातः कामे जननि को मे तातः कस्त्वं कोऽहं कुत आयातः कामे जननि को मे तातः इति परिभावय सर्वमसारम् इति परिभावय सर्वमसारम् विश्वं त्याक्त्वा स्वप्नविचारं भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दम् गेयं गीता नाम सहस्रं ध्येयं श्रीपति रूपमजस्रं गेयं गीता नाम सहस्रं ध्येयं श्रीपति रूपमजस्रं नेयं सज्जन संगे चित्तं नेयं सज्जन संगे चित्तं देयं दीन जनाय च वेतं भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दम् यावत् जीवो निवसति देहे कुशलं तावत् पृच्छति गेहे यावत् जीवो निवसति देहे कुशलं तावत् पृच्छति गेहे गतवति वायो देहापाये गतवति वायो देहापाये भार्या बिभ्यते तस्मिन् काये भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दम् सुखत क्रियते रामभोगः पश्चाद्धन्तशरीरे रोगः सुखतः क्रियते रामभोगः पश्चाद्धन्तशरीरे रोगः यद्यपि लोके मरणं शरणं यद्यपि
यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणं भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दं रथ्याचरपटविरचितकण्ठः पुण्यविवर्जितपन्थः रथ्याचरपटविरचितकण्ठः पुण्यविवर्जितपन्थः नाहं न त्वं नायं लोकः नाहं न त्वं नायं लोकः तदपि न किमर्थं क्रियते शोकः भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दम् कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवादानं कुरुते गङ्गासागरगमनं व्रतपरिपालनम् अथवादानं ज्ञानविहीन सर्वमतेन ज्ञानविहीन सर्वमतेन मुक्तिं न भजति जन्मशतेन भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले सम्प्राप्ते सन्निहिते काले नहि रक्षते दुःकृङ्करणे भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं